ओम नमो वेङ्कटेशाय अन्धिके नमस्कारं इरोजी वीडियो श्रीसरस्वती द्वादशनामस्तोत्रं सरस्वती त्रियं दृष्ट्या विना पुस्तकधारिणी हंसवाह समायुक्ता विद्यादानकरी मम प्रथमं भारती नामं द्वितीयं च सरस्वती तृतीयं देवी चतुर्थं हंसवाहना पञ्चमं जगतीख्यातं षष्ठं वागीश्वरी तथा कौमौरी सप्तमं प्रोक्तम् अष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं वरदायिनी एकादशं क्षुद्रघण्टा द्वादशं भुवनेश्वरी ब्राह्मी द्वादशनामानि त्रिसन्ध्यं यः नरः सर्वसिद्धिकरीं तस्या प्रसन्ना परमेश्वरी సామే వసతు జిహ్వాగ్రే రూపీ సరస్వతి ఇది శ్రీ సరస్వతి ద్వాదశనామ స్తోత్రం సంపూర్ణం ప్లీజ్ లైక్ షేర్ కామెంట్ మరిన్ని శ్లోకాలతో నెక్స్ట్ వీడియోలో కలుద్దాం ధన్యవాదములు